देवहितं जलायोः सतमिन्नो सरदो अन्ते देवाजनरानिश्चकर जनसंपन्नो नाम सुतरासो यत्र पितरो भवन्ति मानो मुद्र्यारे लिखता युर्वन्तो आदित्यो गदितिरन्तरिक्षमदिति माता चतुरः विश्वे देवा अदितिः पञ्चजनः अदितिजातमदितिजरितम् यौः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोपदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वं शान्तिः पृथिवी शान्तिरापः शान्तिरोपदयः शान्तिः ॐ श्री महागणाधिपतये नमः लक्ष्मी नारायणाभ्यां नमः